ब्रह्मरूपमादिमध्यशेषसर्वभाषकम् भावषट्कहीनरूपनित्यसत्तमध्ययम् वङ्मनौति गोचरं च नेति नेति भावितम् तन्नमामि देव देव राम कृष्णमीश्वरम् आदितेयभीहरं शुरारिदैत्यनाशकम् साधुशिष्टकामदं महीशुभारहारकम् सत्मरूपतत्तकं युगे युगे च दर्शितम् तं नमामि देव देव राम कृष्णमीश्वरम् सर्वभूतसर्गकर्मसूत्रबन्धकारणम् येन कर्म पापपुण्यतारतम्य साधनम् बुद्धिवाशसाक्षिरूपसर्वकर्मभासनम् तं नमामि देव देव राम कृष्णमीश्वरम् सर्वजीव पापनाशकारणं भवेश्वरम् शिक्षितं च गर्भवासदेहधानमीदृशम् यापितं सलीलया च येन दिव्यजीवनम् तं नमामि।